व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्धते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य औतों शशोः एङ्गपरूपम् इति सूत्रद्वयस्य व्याख्यानं जायते। औतों शशोः इति सूत्रे अत्र काशिकाकारः इति सूत्रं व्याचक्षाणः कथयति। ओतोमि शशि च परतः पूर्वपरयोः आकारः आदेशः भवति। गां पश्य, गाः पश्य, द्यां पश्य, द्याः पश्य। अर्थात अत्र ओत इति अर्थात ओतः ओकारात् ओकारान्तात् प्रातिपदिकात् इति वक्तुं शक्यते। अमि इति प्रत्ययपरे शशि इति प्रत्ययपरे पूर्वपरयोः दीर्घः आकारः आदेशः भवति। यथा गो अम इत्यवस्थायाम् एवं द्यो अम इत्यवस्थायाम् अत्र अमि पूर्वः इति सूत्रेण पूर्वरूपे प्राप्ते तं प्रबाध्य अनेन सूत्रेण अत्र उभयो स्थाने आकारादेशे गां पश्य द्यां पश्य इति रूपं भवति। एवमेव गोषस् इत्यवस्थायां शकारस्य संज्ञायां जातां गोस इत्यत्र प्रथमयोः पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घस्य प्राप्तिर्भवति। तं प्रबाध्य अनेन दीर्घः आकारः आदेशः भवति पूर्वपरयोः स्थाने। तेन गास द्यास इति सकारस्य वृत्ते विसर्गे च कृते सति गाः पश्य द्याः पश्य इति भवति। अत्र द्यो शब्दोऽपि ओकारान्तः एव विद्यते। द्यौ इति एवं रूपेण औकारान्तः नास्ति इति तस्य कथनस्य आशयः। द्यो इति आकारान्तः शब्दोऽपि वर्तते। ततोऽपि परं सर्वनामस्थानं णित् इष्यते। तेन नाप्राप्तायां वृद्धौ अयम् आकारः विधीयमानः तां बाधते। तां बाधते इत्युक्ते अत्र वृद्धिं बाधते इत्यर्थः। अमिति द्वितीयैकवचने गृह्यते शसा साहचर्यात्। तेन शुपि इति चाधिकारात् तेन अचनवम् असुनवम् इत्यत्र यत अम वर्तते तिङि तस्य ग्रहणं न भवति। अनेन स्पष्टं भवति। एवं रूपेण अत्र एतस्य व्याख्यानं काशिकाकारेण विहितम्। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद्विषये किं कथयति। भाष्यकारः एतस्मिन् सूत्रे कथयति ओतः तिङि प्रतिषेधः। ओत इत्यनेन तिङि विषये एतस्य प्रतिषेधः कथनीयः। अर्थात ओकारात् तिङि परे अत्र आकारान्तः देशः न भवति। ओतः तिङि प्रतिषेधो वक्तव्यः। यथा अचिनवम् असुनवम् इत्यत्र
तत्र लङ् लकारे मिपः स्थाने अत्र अम् इति आदेशः भवति। तस्थस्थ इवां तां जय श्री राम। अत्रापि अचीनु अम् असूनु अम् इत्यवस्थायाम् अत्र अनेन पूर्वपरयोः स्थाने अत्र यतो हि अत्र अचीनु अम् असूनु अम् इत्यवस्थायाम् अत्र गुणे सति अचिनो अम् असुनो अम् इत्यरूपं जायते। अत्र अवादेशस्य प्राप्तिर्भवति। ओतोम शसो इत्यत्र अमि परे अत्र पूर्व तत्र दीर्घादेशस्य प्राप्तिर्भवति। जय श्री राम। किंतु अत्र शस साहचर्येण अमः अपि सुपः एव ग्रहणात् तिगादेशस्य अमः ग्रहणं न भवति इति धिया अत्र ओतस्तिङ् प्रतिषेधः इति भाष्यकारः तत्र टिक्कारः कथयति, तस्य व्याख्यानं च भाष्यकारः करोति। एवं अत्र प्रसंगः सञ्जातः। भाष्यकारः कथयति, प्रश्नः पूर्वं वदति, स तर्हि प्रतिषेधो वक्तव्यः उच्यते न वक्तव्यः। अत्र गोग्रहणं करिष्यते, आगोतः इति वक्तव्यम्। अर्थात् अत्र गोग्रहणं वर्तते, आगोतः इति अर्थात् गोतः आकारात् आदेशः भवति इति कथनीयम्। गोग्रहणे द्योरूपसङ्ख्यानं, गो इति ग्रहणेन द्यो इत्यस्यापि ग्रहणं भवति। गोग्रहणे द्योरूपसङ्ख्यानं कर्तव्यं, द्यां गच्छ इत्यत्र भवति। एवं रूपेण अत्र भाष्यकारः कथयति, अत्र तादृशः प्रतिषेधस्य कथनस्य आवश्यकता नास्ति। अत्र गोग्रहणं करिष्यते, तत्र आगोतः इति वक्तव्यम्। अर्थात् गोतः आकारः एव भवति, एवं रूपेण कथनीयम्। एवं गोग्रहणेन द्यौ इत्यस्य ग्रहणं भवति इति तात्पर्यं वर्तते। अर्थात् गोग्रहणमत्र द्यौ इत्यस्यापि उपलक्षिकं भवति इति धिया अत्र ज्ञातव्यं वर्तते। अग्रे उच्यते समासाच्च प्रतिषेधः। समासाच्च प्रतिषेधो वक्तव्यः। अर्थात् समास घटकः यः गोशब्दः तस्य ग्रहणम् अत्र न भवति। यः असमस्तः गोशब्दः तस्य ग्रहणं भवति। तेन चित्रगुं पश्य शबलगुं पश्य इत्यत्र न भवति। ननु आ ओतः इत्युच्यमाने समासात् प्रतिषेधो वक्तव्यः। अत्र आ ओतः इत्युच्यमानेपि समासात् प्रतिषेधो वक्तव्यः। उच्यते न वक्तव्यः। ह्रस्वत्वे कृत्वे न भविष्यति। यदा ह्रस्व भवति तदा न भवति। इदमिह संप्रधार्यम् आत्मं क्रियताम् ह्रस्वत्वं क्रियताम्। यतो हि अत्र चित्रा गावः अस्य इति चित्रगो इत्यत्र गोस्त्रोरुसर्जनस्य इत्यनेन ह्रस्व अभवत्। कथमिति? तो गो शब्दः तत्र उपसर्जनसंज्ञकः भवति एकवक्तौ चापूर्वनिपाते इति सूत्रेण, तेन तस्य ह्रस्वः भवति। फलतः अत्र भाष्यकारः कथयति, अत्र इदं हि संप्रधार्य आत्मं क्रियतां ह्रस्वत्वं क्रियतां किमत्र कर्तव्यम्? तत्र पुनः समादधाति, परत्वात् आत्मं करणीयम्। यत्र ह्रस्वस्य प्राप्तिर्भवति आत्मस्य प्राप्तिर्भवति तदा पूर्वम् आत्मं करणीयम्। तदा वार्तिककारः कथयति, न वा बहिरंगलक्षणत्वात्। अर्थात् अत्र आत्मविधानं न करणीयं परत्वात्। कथमिति? कथं न वक्तव्यः? किं कारणं? बहिरंगलक्षणत्वात्। बहिरंगलक्षणम् आत्मम् अन्तरंगं ह्रस्वत्वम्। अर्थात् ह्रस्वविधानम् अन्तरंगं भवति, आत्मविधानं बहिरंगं भवति। असिद्धं बहिरंगम् अन्तरंगे। ह्रस्वे कर्तव्ये बहिरंगम् आत्मम् असिद्धं भवति। तदा भवान् कथयति, ननु च आगोतः इत्युच्यमानेऽपि समासात् प्रतिषेधो न वक्तव्यः। कथं? ह्रस्वते कृते न भविष्यति। ह्रस्व स्यात् तर्हि तत्र आत्मं न स्यात्। उच्यते तत्र भवितुम् अर्हति। कथम्? अस्थानिवद्भावात् प्राप्नोति। तत्र
गो इत्यत्र स्थानिवाद गोत्वम आयाति तदा तत्र आत्मं भवति। यदा उच्यते ननु च ओतः इत्युच्य माने प्रस्थानित भावात् प्राप्नोति, तदा उच्यते यदा ओतः इत्युच्यते तर्हि स्थानिभावात् कथं प्राप्नोति इति प्रश्नस्य आशयः। तदा उच्यते नेत्य, अर्थात् तत्र स्थानिभावः न भवितुमर्हति। कथम्? अनल्विधौ स्थानिवद् भावः, अर्थात् अनल्विधौ इति निषेधः स्यात् तत्र स्थानिभावस्य, अतः तत्र प्रवृत्तिः न भवितुमर्हति। आगोतः इत्युच्यते मानेऽपि न दोषः प्रतिषिध्यते त्र स्थानिवद् भावः। गोः पूर्वणित्वात् स्वरेषु स्थानिवन् न भवति। गोः पूर्वणित्वात् स्वरकर्तव्य स्थानिवद् भावः न भवति। स एव तर्हि दोषः गोग्रहणे द्योरुपसंख्यानम्, यः दोषः अत्र गोशब्दे भवति स एव दोषः द्यौ इत्यत्र भवति। तदा उच्यते भवतु न एवं भूतः भवितुमर्हति। अत्र ओतोम शशो इत्यत्रस्य आगोतः इति यदा भवान् वदति तथा सर्वं भवितुमर्हति, किन्तु सूत्रभेदः स्यात्। यतोहि ओतोम शशो इति सूत्रं वर्तते, भवता तथैकने आगोतः इत्येव सूत्रं स्यात्। तदा उच्यते यथा न्यासमेव अस्तु, यथा स्वरूपं वर्तते तथैव तस्य रूपं भवति। तदा उच्यते भवान् पूर्वं कथितवान् ओतोम शशो यदा उच्यते तर्हि तिङि प्रतिषेधः वक्तव्यः, तस्य निर्धारणं निराकरणं कथं भवितुमर्हेत्? उच्यते अत्र न दोषः। कथमिति? सुबधिकारात् सिद्धम्। सुपि च सूत्रेण अत्र सुपः अधिकारः वर्तते। सुपि इति सुपि च इत्यस्मात् सुप् इत्यनुवर्तते। अर्थात् ओतः सुपि आमिषसि परे पूर्वपरयोः आ इति आदेशः भवति, आकारः इत्यादेशः इति रूपं निष्पद्यते। प्रश्नः भवति सुपि इति आदेशः कस्मात् सूत्रात् सुपि इति पदं कस्मात् सूत्रात् अनुवर्तते? सुपि च इत्यस्मात् अनुवर्तते, अन्यस्मादपि कस्मादपि सूत्रात् अनुवर्तते। तदा उच्यते वा सुप्यापि शले इत्यस्मात् अनुवर्तते। तदा पुनः प्रश्नः भवति यदि वा सुप्यापि शले इत्यस्मात् अनुवर्तते तदा यथा सुपि इत्यस्य अनुवृत्तिर्भवति तथैव वा इत्यस्यापि अनुवृत्तिः स्यात्। यतोहि एक योग निर्दिष्टानां सही प्रवृत्ति सही निवृत्ति उभयोः अत्र अनुवृत्तिः स्यात्। तेन वैकल्पिकी प्रवृत्ति अत्र एतत्सूत्रतः स्यात्। तदा उच्यते एवं न शुभग्रहणम् अनुवर्तते, वाग्रहणम् अत्र निवृत्तं भवति, वाग्रहणस्य अत्र निवृत्तिर्भवति। तदा उच्यते कथम् इत्थं भवितुमर्हति? एकस्मिन् एव सूत्रे वा इति सुपि इति च उभयोः पाठः वर्तते। अत्र एक योग निर्दिष्टत्वं वर्तते उभयोः। तदा एक योगे निर्दिष्टयोः एकदेशः कथम् अनुवर्तेत? उभयोः अनुवृत्तिः सहैव स्यात् इति प्रश्नः पुनः जागर्ति। तदा उच्यते एक योगे च एकदेशानुवृत्तिः अन्यत्रापि, अर्थात योग निर्दिष्टानामपि एकदेशानुवृत्तिर्भवति। अतएव एषा परिभाषा तत्र सिद्ध्यति, क्वचित् एकदेशोऽप्यनुवर्तते। तेन अत्र केवलं सुपित्यस्यापि अनुवृत्तिर्भवितुमर्हति, अन्यत्रापि न अवश्यमेव। केवलम् एव अत्रैव न दृश्यते यत् एकदेशस्य अनुवृत्तिः अत्र भवतु अन्यत्र न भवतु, अन्यत्र एकदेशां सर्वेषां तत्र सहैव अनुवृत्तिर्भवतु। अन्यत्रापि इष्टस्थले एवं दृश्यते। क्व दृश्यते एवं? यत्र एकदेशस्य अनुवृत्तिर्भवति। यथा एकं सूत्रं वर्तते जय श्री राम। अलगुत्तरपदे इत्यस्य अलुक् इत्यस्य अधिकारः अत्र प्रागनङ् आनङ्गृतो दन्ते इत्यत्र आनगः प्राक् अलुक् इत्यस्य अधिकारः वर्तते। उत्तरपदस्य अधिकारः अत्र प्रागङ्गाधिकारः अङ्गस्य इत्यधिकारात् प्राक् वर्तते। तेन अलगुत्तरपदे इति सूत्रे अलुक् इत्यस्य उत्तरपदस्य एक योग निर्दिष्टता वर्तते, किन्तु उभयोः अधिकारः भिन्ने भिन्ने स्थले वर्तते। अलुक् इत्यस्य अधिकारः आनङ्गृतो द्वन्द्वे इत्यस्मत् इति सूत्रात् प्राक् अनगाधिकारः प्रागनगः वर्तते।
उत्तरपदस्य अधिकारः अंगस्य इति सूत्रात् प्राग् वर्तते, तो अनेन ज्ञायते क्वचित् एकदेशोऽप्यनुवर्तते इति। कारणं किमस्ति? यस्य स्वरितत्वं प्रतिज्ञायते तदेव अनुवर्तते, न अन्यत्। यदा अत्र वा सुप्यावशलीति वा इत्यत्र सुपि इत्यत्र उभयत्र स्वरितत्व प्रतिज्ञानं स्यात् तर्हि उभयोः अनुवृत्तिरत्रापि स्यात्। किन्तु एवं नास्ति, केवलं सुपि इत्यत्रैव स्वरितत्वं ज्ञायते, फलतः अत्र तस्य अनुवृत्तिर्भवति। एवमेव अलुक् उत्तरपदे इति सूत्रेऽपि अलुक् इत्यस्य यत् स्वरितत्व प्रतिज्ञानं तत् प्राग् अनगः वर्तते इत्यस्मात् कारणात् अनगः प्राग् एतस्य अधिकारः भवति। उत्तरपदे इत्यस्य अत्र स्वरितत्व प्रतिज्ञानं यद् वर्तते तत् तस्य अंगस्य इति अधिकारसूत्रात् प्राक् तस्य अधिकारः निश्चीयते। तो एवं यावत् स्वरितत्व प्रतिज्ञानं तावदनुवृत्तिः इति एतस्य आशयः। तो एवं अत्र अनया रीत्या तस्य सिद्ध्यति। फलतः अत्र तिङ् इति कथनस्य आवश्यकता नास्ति, सुप् इत्यस्य अनुवर्तनस्य सत्त्वात्। अपि च अग्रेपि कथ्यते एवमपि, अर्थात् एवं स्वीकारेपि दोषः आपतति। कथम्? अम्युपख्यानं वृद्धिबलीयस्त्वात् अम्युपसंख्यानं कर्तव्यम्। यतो हि अम् इत्यत्र किमस्ति? अत्र गो अम् इत्यवस्थायाम् अत्र ओतोम शशो इति सूत्रेण आकारस्य प्राप्तिर्वर्तते। एवमेव अत्र वृद्धिर्प्राप्तिर्वर्तते। तभ्युत्थानं वृद्धिबलीयस्त्वात् तभ्युत्थानं कर्तव्यम्, अभ्युपसंख्यानं कर्तव्यम्। गां पश्य, किं पुनः कारणं सिद्ध्यति? वृद्धिबलीयस्त्वात् परत्वात् वृद्धि अत्र प्राप्नोति। तो वृद्धिर्न स्यात् एतदर्थं तथा करणीयम् अत्र इति भाष्यकारः अत्र कथयति। यतो हि अत्र किं भवति? अत्र सूत्रं वर्तते, यह सूत्रम् अत्र णिद्वद्भावं करोति। गोतोणिति सूत्रं, गोतोणिति सूत्रं यद् वर्तते तत् सूत्रम् अत्र किं करोति? णिद्वद्भावं करोति। अत्र गो शब्दात् सर्वनामस्थानं स्यात्, तेन गोम् इत्यत्र णिद्वद्भावः स्यात्, णिद्वद्भावः सत्त्वात् अत्र वृद्धिः स्यात्। अतः वृद्धि विधानस्य वारणं कथं करणीयं भवेत् इति विषये प्रश्नः। तदा उच्यते परत्वात् तद्वृद्धिः प्राप्नोति उच्यते नवा अनवकाशत्वात्, नवा वक्तव्य, अर्थात् वृद्धि अत्र न वक्तव्या। कथमिति? यतो हि वृद्धि अत्र सु इत्यत्र औ इत्यत्र जस् इत्यत्र चरितार्थः वर्तते। अत्र ओतोम शसो इति सूत्रं तु अचरितार्थं भवति। अचरितार्थात् अत्र अनवकाशः भवति। तो अनवकाशः विधि अपवादः भवति। अतः अनवकाशत्वात् अनवकाशम् आत्मं वृद्धिं बाधिष्यते। अनवकाशः अयम् आकारान्तादेशः, अत्र क्षमतां तत्र आकाराः आदेशः वृद्धिं बाधिष्यते, अपवादत्वात् वृद्धिं बाधिष्यते। तदा उच्यते एवं नास्ति। तत्र आत्मम् अनवकाशः न अनवकाशं नास्ति। किं तस्य अवकाशत्वं वर्तते? उच्यते द्यां गच्छ इत्यत्र तस्य अवकाशः भवति। अतः द्यां गच्छ इत्यत्र चरितार्थः भवति। यतो हि तत्र गोतोण इत्यस्य प्राप्तिरेव नास्ति। द्यौ शब्दे तत्र एतस्य चरितार्थता भवति। तदा उच्यते द्योश्च सर्वनामस्थाने वृद्धिविधिः। द्योश्च सर्वनामस्थान विषये वृद्धिर्विधेया, अर्थात् तत्र वृद्धिर्प्राप्नोति। तत्र वृद्धिम् अनवकाशत्वात् प्रबाध्य तत्रापि आत्मं स्यात् एतदर्थम् अत्र अनवकाशः आत्मं भवति। उच्यते किं प्रयोजनम्? अत्र
अत्र द्यौश्च श्रवणस्थाने वृद्धिर्विधेया किं प्रयोजनं भवति? अर्थात् तत्र एवम् उच्यते गोतोणिति सूत्रे अत्र गो इति शब्दः न कार्यः, अपि तु ओतोणिति करणीयम्। तेन ओकारान्तः यः शब्दः तस्मात् विहितं यत् सर्वनामस्थानं तरणिद्वत् भवति, तस्मिन् यत् सर्वनामस्थानं तरणिद्वत् भवति, एवं करणीयम्। तेन कश्चन न दोषः भवति इति तत्र उच्यते। एतस्य तात्पर्यं द्यो सर्वनामस्थाने वृद्धिर्विधेया। वृद्धिर्कथं स्यात्? यदा ओतोणिति इति सूत्रस्य स्वरूपं तत्र स्यात्। अतएव कैयटः कथयति ओतोणिति सूत्रं पठितव्यं गोत इत्योकारान्तोपलक्षणार्थं वा व्याख्येयम्। अर्थात् गो इति शब्दः अन्यस्य ओकारान्तस्य उपलक्षकः भवति, तेनापि तत्र करणं सिद्धते। वर्णनिर्देशैः तपरत्वं प्रसिद्धं, वर्णनिर्देश तत्र परत्वं प्रसिद्धं भवति इति तात्पर्यं वर्तते। अतएव एतस्य विषये नागेशापि कथि उपलक्षणत्वेन व्याख्याने बीजं वर्णयति। तो तत्र एतद्द्वये भिन्न तत्र नमोकारान्तारां तो अनभिधानते। एतद् भिन्न नमो अकार नमो इत्यत्र ओकारान्तस्य ग्रहणम् अत्र न भवति अनभिधानात् इति तत्र नागेशः कथयति। यद्याव इन्द्रेति दर्शनात्, यद्याव इन्द्रते शतं शतं भूमि स्युः, तो यावता च इदानीं द्योरपि सर्वनामस्थाने वृद्धिर्विधीयते। अनया रीत्यात्र ज्ञायते यत अनवकाशम् आत्मं वृद्धिं बाधिष्यति। तो इत्थम् एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण अत्र सम्यक्तया विहितम्। अग्रे तावत् सूत्रं वर्तते, तत्र एङि पररूपम् इति सूत्रं वर्तते। एङि पररूपम् इति सूत्रविषये अत्र तावत् काशिकाकारः पूर्वम् एतस्य सूत्रस्य व्याख्यानं विदधाति। अत्र एङि पररूपम् इति सूत्रेऽपि अत्र आद्गुणः इत्यस्मात् आत् इत्यस्य अनुवृत्तिर्जायते। एवं उसर्गाद्रिति धातौ इति सम्पूर्णं सूत्रम् अनुवर्तते। तेन अवर्णान्तात् उपसर्गात् एङादौ धातौ परे क्षम्यतां तत् उसर्गाद्रिति धातौ इति सूत्रात् उसर्गात् इति धातौ इति च इति पदद्वयम् अनुवर्तते। तेन अवर्णान्तात् उपसर्गात् एङादौ धातौ परे पूर्वपरयोः पररूपमेकादेशो भवति इति सूत्रार्थः सम्पद्यते। इदं सूत्रं वृद्धिरेच इत्यस्य अपवादः भवति। यथा उपलेलयति, प्रेलयति, उपोषति, प्रोखति इत्यादीनि उदाहरणानि सन्ति। उपधन एलयति, प्रधन एलयति, उपधन ओषति, प्रधन ओखति। एवं एतेषां प्रयोगाणां सन्धिविच्छेदः। अत्र अवर्णान्तः उपसर्गः भवति उप इति प्र इति उभयत्र। तस्मात् एङादिधातुः एलयति यत्र एल इति, ओषति इत्यत्र उष इति, प्रोखति इत्यत्र ओष इति। एवं एङादिधातुषु परेषु अत्र यः अवर्णान्तः उपसर्गः प्रधन एलयति, प्रधन उपधन एलयति, प्रधन एलयति, उपधन ओषति, प्रधन ओखति। अत्र चतुर्षु स्थलेषु पररूपे सति उपेलयति, प्रेलयति, उपोखति, उपोषति, प्रोखति इति रूपं भवति। केचिद् वाक्शुप्याक्षरेः इत्यनुवर्तयन्ति, इत्यस्य अनुवृत्तिं कथयन्ति। तच्च वाक्यभेदेन सुब्धातौ विकल्पं करोति। उपेडकीयति, उपैडकीयति, उपनो उपोदनीयति, उपौदनीयति। अत्र वैकल्पिकी प्रवृत्ति अत्र एकदा पररूपम् एकदा अत्र वृद्धिर्भवति। अग्रे तावत् वार्तिकम् अत्र पठितं वर्तते। एतस्मिन् सूत्रे भाष्येऽपि तत् भविष्यति। शकन्ध्वादिषु पररूपं वाच्यम्।
शक अंधु शकंधु कुल अटा कुलटा एवं रूपेण त्राय पर रूपम दृश्यते। एवमेव सीमन्तः केशेषु सीम्नः अन्तः सीमन्तः। अत्र केशवेश विषये तत्र सीमन्त इति सीम अन्त इति पररूपे सति सीमन्तः इति। अन्यत्र अर्थात केशवेश भिन्नेषु स्थलेषु सीमान्तः इति रूपं जायते न तु सीमन्तः इति। एवे चानियोगे च पररूपं वक्तव्यम्। अनियोग विषये यत्र एव शब्दः तत्र पररूपं भवति। इह एव इहेव अद्य एव अद्येव। यत्र अनियोगे वर्तते तत्र तु भवति इहैव भव मा अन्यत्र गाः मा गाः। अत्र एव शब्दः अत्र नियोगे, नियोगः नाम अवधारणं निश्चयः अन्ययोगे व्यवच्छेद विषये तत्र भवति चेत् तद् विषये अत्र उच्यते। अर्थात अनियोगे यत्र भवति सामान्येन यत्र प्रयुक्तः भवति एव शब्दः तत्रैव पररूपं भवति अनेन वार्तिकेन। अग्रे तावत् ओत्तोष्ठयोः समासे वा पररूपं वक्तव्यम्। अर्थात ओतु शब्द परे ओष्ठ शब्द परे च समास विषये पररूपं भवति विकल्पेन भवति। यदा समासः न यदा पररूपं न भवति तदा वृद्धिर्भवति। यथा स्थूल ओतु स्थूलोतु स्थूलौतु बिंब ओष्ठी बिंबौष्ठी बिंबोष्ठी। समास इति किं? तिष्ठ देवदत्तौष्ठं पश्य। अत्र तु तथा नास्ति। यतोहि यत्र समासः कथं नास्ति अर्थात् तिष्ठ इति पदेन देवदत्त इत्यस्य तत्र अन्वयः, ओष्ठ इति पदस्य पश्य इति क्रियायाम् अन्वयः। फलतः अत्र भिन्नं वाक्यं न तु समासः, किन्तु उभयोः वाक्ययोः संधि विषये अत्र देवदत्त इति संबोधन पदम् ओष्ठ ओष्ठम् इति भिन्नं पदम् उभयोः सन्निधाने अत्र संहितायाम् अत्र वृद्धौ सत्यां देवदत्तौष्ठं पश्य इति भवति। एमन्नादिषु छन्दसि पररूपं वाक्यम्। तत्र एमन् शब्द विषये अत्र विकल्पेन अत्र पररूपं भवति छन्दसि विषये। तेन अपां त्वा एमन् अपां त्वेमन् अपां त्वा ओद्मन् अपां तोद्मन् एवं रूपेण काशिका ग्रन्थे तस्य सूत्रस्य सम्यक् व्याख्यानं वर्तते। पश्यामः वयं भाष्यग्रन्थ। भाष्यकारः एतद्विषये किं विचारयति? भाष्यकारः कथयति पररूपग्रहणे तुन्नोर्विनिपात उपसंख्यानम्। अर्थात पररूप प्रकरणे तूनु इत्यनयोः वकारादौ निपातः उपसंख्यानम्। अर्थात पररूप प्रकरणे तूनु इति पदयोः वकारादौ निपातः उपसंख्यानम्। वकारादि रूपेण तत्र उपसंख्यानं करणीयम्। तु वै त्वै एवं वै न्वै तु वै त्वै नु वै न्वै एवं रूपेण उपसंख्यानं करणीयम्। अत्र वकारादौ इत्येव कथं कथितम्? वकारादौ इति किमर्थम् उच्यते? यथा त्वार्चत् न्वार्चत् तु आर्चत् नु आर्चत्। अत्र तथा न भवतु। एतदर्थम् अत्र उच्यते। तेन अत्र किं भवति? यणि सति क्षमतां तत्र अत्र त्वावत् न्वावत् अत्र वकारादौ स्वरूपम् एतस्य नास्ति। तत्रापि न स्यात् एतदर्थम् अत्र उच्यते त्वावत् न्वावत्। तो त्वावत् न्वावत् इत्यत्र अत्रापि
अनिष्टम रूपम प्रसज्जेत अत्र पररूपे सति तदर्थम अत्र उच्यते। अत्र निपातः इति किमर्थम्? अत्र वकारादौ निपाते उपसंख्यानं कर्तव्यम् इति एतस्य कथनस्य आशयः कः? अत्र उच्यते यत्र निपातः नास्ति तत्र न भवेत्। यथा तु वानि नु वानि, अत्र वानि इति निपातः न भवति, अत्र दोषः न भवति। अत्र वानि इति यद् रूपं वर्तते तत् एतस्य अर्थः कः? तु वानि नु वानि। अत्र वा गतिगन्धनयोः इति धातोः लोट् लकार मध्यम उत्तम पुरुषस्य एकवचनस्य वानि इति रूपं भवति। वानि वाव वाम इति रूपं जाते। वातु वातः वातु वातां वान्तु वाहि वात्तं वात वानि वाव वाव एवं रूपेण एतस्य स्वरूपं भवति। तेन वानि इत्यस्य तो वातेः लोडुत्तमैकवचनस्य एतत् रूपं वर्तते। उच्यते अग्रे तावत् नवा निपातैकत्वात्। नवा कर्तव्यं किं कारणं? निपातैकत्वात्। एक एव अयं निपातः त्वयि न्वयि इति भिन्नं स्वरूपं तस्य नास्ति। तु वै नु वै इति न, त्वयि न्वयि इति निपातान्तरं वर्तते। स निपातः एव। अर्थभेदात् एको निपातः अत्र उच्यते। अर्थभेदाभावात्, अर्थः नास्ति तत्र, अर्थभिन्न अर्थभिन्ना नास्ति। एक निपातत्वम् अर्थभेदाभावात्, अतएव एक निपातत्वं वर्तते। उभयोः अर्थभेदा नास्ति। त्वयि इत्युच्यतां वा न्वयि वा इत्युच्यतां वा। अग्रे उच्यते एवे चानियोगे पररूपं वक्तव्यम्। इह एव इहेव अद्य एव अद्येव। अत्र अनुयोगार्थे विद्यमाना यः एव तस्मिन् परे अत्र पररूपः कथनीयः इत्यस्य आशयः। तेन इहेव अद्येव इति सिद्ध्यति। अनियोग इति किमर्थम्? इहैव भव मा स्मगाः अत्रैव त्वम् इह वयं सुसेवाः। तो अत्र एव इह एव अत्रापि पररूपं न भवति। कथम्? अत्र नियोगे अर्थे एव शब्दः वर्तते। अतएव अत्र एवेचानियोगे इति वार्तिकं कथनीयम्। येन अनुयोगार्थे विद्यमानः यः एव तस्मिन् परे पररूपं स्यात्। अग्रे तावत् अन्यद् वार्तिकं भवति शकन्ध्वादिषु च, अर्थात् सकन्ध्वादिगण पठितेष्वपि पररूपं वक्तव्यम् इत्यर्थः। तेन शक अन्धो शकन्धुः कुल अटा कुलटा सीम अन्तः सीमन्तः। अत्र सीमन्तः केशवेशेषु इत्युक्तं वर्तते। सीमन्तः केशवेशेषु इति शकन्ध्वादिगण पठितं गणसूत्रम् अथवा गणवार्तिकम् इति वक्तुं शक्यते। तत्र सीमन्तः केशवेशेषु इत्युक्तं वर्तते गणे एव। तत्र केशेषु इति किं? यो हि सीम्नः अन्तः, तत्र सीमन शब्दः यत्र अवधि विषये वर्तते। यथा एतस्य क्षेत्रस्य सीमा अयमेव वर्तते। सीमन इति शब्दः पुल्लिङ्गः भवति, तद्विषये एवमुच्यते। अतएव अत्र उच्यते यो हि सीम्नः अन्तः सीमन्तः, सः सीमन्तः न भवति, सीमान्तः भवति। एवं ओत्तोष्ठयोः समासे वै इति अपरं वार्तिकं भवति। अर्थात ओतु शब्दे ओष्ठ शब्दे च परे समास विषये अवर्णान्तात् ओतु शब्दे परे अवर्णान्तात् ओष्ठ शब्दे परे पूर्व परे स्थाने पररूप एकादेशः भवति। कुत्र? समासे एव, वाक्ये न, समासे भवति। ओत्तोष्ठयोः समासे वा पर वैकल्पिकी प्रवृत्तिः एतस्य वार्तिकस्य भवति। तेन स्थूलश्चासौ ओतुः इति स्थूलौतुः, ओतुः बिडालः,
विडालः अत्र ओतु शब्देन उच्यते। स्थूलश्चासौ ओतु स्थूलौतु पक्षे स्थूलौतु इति भवति। बिम्बोष्ठी एवमेव तत्रापि बिम्बौ ओष्ठौ यस्याः सा बिम्बोष्ठी बिम्बः रक्तवर्णः एवं रूपेण बिम्बौष्ठी बिम्बौष्ठी इति पक्षे भवति। एवमेव अग्रे वार्तिकं भवति एमनादिषु छन्दसि एमनादिषु छन्दसि पररूपं वक्तव्यम् अर्थात एमनादिषु परेषु अवर्णात् एमनादिषु परेषु छन्दसि पररूपं वक्तव्यम् तेन अपां त्वेमंसादयां म्यपां त्वोदमंसादयामि अत्र त्व इमन् त्व उद्मन् ओदमन् त्व एमन् त्व ओदमन् एतेषु परेषु अत्र अवर्णान्त शब्दः त्व इति अत्र प्राप्तां वृद्धिं प्रबाध्य अनेन वार्तिकेन अत्र पररूपे सति त्वेमन् दोद्मन् एवं भूतानि उदाहरणानि सिद्धन्ति। तो एवं एतस्यापि सूत्रस्य सम्यक्तया व्याख्यानं भगवता भाष्यकारेण विहितम्। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।